अथ पौष शुक्ल एकादशी कथा युधिष्ठिर उवाच कथिता वै त्वया कृष्ण सफल एकादशी शुभा कथयस्व प्रसादेन शुक्ला पौषस्य भवेत् किं नाम कुपितिस्तस्य को देवस्तत्र पूज्यते कस्मै तुष्टुरिषिकेशस्त्वमेव पुरुषोत्तमः श्रीकृष्ण उवाच शृणु राजन् प्रवक्ष्यामि शुक्ला पौषस्य भवेत् तस्य विधिं महाराज लोकानां च हिताय एव हि पूर्वेणापि राजन् कर्तव्यस्य प्रयत्नतः पुत्रनेति च नाम्नासौ सर्वपापहरा परा नारायणोऽधिदेवास्यो कामदः सिद्धिदायक न परतरं काचित् त्रैलोक्ये सचराचरे विद्यावन्तं शश्वन्तं करोति तं न हरं हरि ये करोति पुत्रदाय भरतं कल्याणकारकं शृणु राजन् प्रवक्ष्यामि यः पापहरं वरं पूर्वी भद्रावती नाम्नि राजा तत्र सुकेतुमान् तस्य राजपुत्रराज्ञी च शैब्यानाम्नीति विश्रुता पुत्रहीनेन राज्ञा च कालो नीतो महोरथै नैवात्मजं निर्पोलेभे वंशकर्तारमेव च तेनैव राज्ञधर्मेण चिन्तितो बहुकालतः किं करोमि को गच्छामि श्रुतप्राप्ति कथं भवेत् न राष्ट्रे न कुले सख्यं लेभे राजा सुकेतुमान् शैब्ये एकान्तया सार्धं परतेऽहं दुःखितो भवत् अपुत्रस्य हितं नास्ति इह लोके परत्र च आबुभौतं पति नित्यं चिंता शोकपरायण पीतरस्तु जलं दत्तं कौश्रमुपभुञ्जते राज्ञ पश्चान्न पश्यामो यस्मान् सन्तर्पयिष्यन्ते ककरिष्यन्ति श्राद्धादीन् पितृकार्यं तदातु नः इत्येव सस्मरन्तोष्यः पितरो दुःखिनो भवन् तेषां तद्दुःखमूलं च ज्ञात्वा गिराजाप्यतप्यतः न बान्धवान् मित्राणि न चैव सुहृदस्तथा रोचन्ते तस्य भूपस्य न गजाश्वपदातयः नैराश्यं भूपतेस्तस्य मनस्यैवमजायतः नरस्य पुत्रहीनस्य नास्ति वै जन्मनः फलम् अपुत्रस्य गृहं शून्यं हृदयं दुःखितं सदा पितृदेवमनुष्याणां नारायणत्वं सुतं विनः तस्मात् सर्वप्रयत्नेन श्रुतम् उत्पादयन् नरः इहलोके सस्तेषां परलोके शुभा गतिः येषां तु कर्मकर्तॄणां पुण्यं जन्म शतोद्भवम् आयु आरोग्य सम्पत् च तेषां गृहे प्रवर्तते पुत्रपौत्राश्च लोकाश्च भवेयुः पुण्यकर्मणां पुण्यं विना च न प्राप्तिः विष्णुभक्तिं विना तथा पुत्राणां सम्पदो वापि विद्यायाश्च मे मतिः एवं विचिन्त्यमानसौ राजा शर्मन् लब्धवान् परत्विषये चिन्तयद् राजः निश्चिते चिन्तयेत् तथा ततश्चात्मविनाशं बहिः विचारयेथ सुकेतुमान् आत्मघाति दुर्गतिं च चिन्तयित्वा तदा नृपः दृष्ट्वात्मदेहप्रक्षिणम् उपत्रं तथैव च पुनर्विचार्यात्मबुद्ध्यात्मनो हितकारणम् अश्वारूढस्ततो राजा जगाम गहनं वनं पुरोहितादाय सर्वे न जानन्ति कथं नृपं गम्भीरे विपिने राजा मृगपच्छिनि सेवितेः विचचार तदा तस्मिन् वने वृक्षान् विलोकयन् बटनश्चोऽथ बिल्वाश्च खर्जूरान् पनसास्तथा बकुलान् सप्तपर्णाश्च तेदुकास्तिलकानपि शालास्तालस्तमालाश्च ददर्श सरलान् नृपः ईगुदीन् कुकुभाश्चैव श्लेष्मान्तकविभीतकान् शल्लकीकरमरदाश्च पाटलान् खदिरानपि शाखाश्चैव पलाशाश्च सवितान् ददृशे नृपः मृगव्याघ्रवराहश्च सिंहच्छाघानुगा निर्गादपि ददर्श भुजगान् राजा वल्मीकादभिनीरशरतान् तथा वनगजान्मत्तान् कलभैः ससङ्गतान् गवयन् कृष्णसारङ्गा शृङ्गालाञ्छशकानपि वनमार्जारकान् कुर्यान् झल्लकास्मद्रानपि युथपाश्चतुर्दत्तान् करिणीर्गणमध्यगान् तान् दृष्ट्वा चिन्तयामास आत्मनस्मग्रजान् नृपः तेषां स विचरन् मध्ये राजशोकमवापः महर्दाश्चर्ये संयुक्तः ददर्श विपिनं नृपः क्वचित् शिवारुतं शृण्वन् लुलुकविरुतं तथा तास्तान् पक्षिगणान् पश्यन् बभ्रामं वनमध्यगः एवं ददर्श गहनं नृपमध्ये गतो रवौ क्षुद्रभ्यं पीडितो राजः हितश्चेत् तस्य धावतिः चिन्तयामास नृपतिः सशुल्कगलकन्धर मया तु किं कृतं कर्म प्राप्तं दुःखयदीदृशं मया च तोषिता देवा यज्ञै पूजाभिरेव च तथैव ब्रह्मणादानैः तोषिताभीष्टभोजने प्रजाश्च यथा कालं पुत्रवत् परिपालितः कस्मात् दुःखमयं प्राप्तं ईदृशं तारुणं महत् इति चिन्तापरो राजा जगामाथाग्रतो वनं सुकृतस्य प्रभावेण सर्वदुष्टं मनोरमम्
मानसं स्पर्धमानं च पद्मिनी परिशोभितं कारण्यैर्वैश्चक्रवाकैराजं षष्ठनादितं मकरैर्बहुभिर्युक्तं मत्स्यजालैतरैर्युतं समीपे सरसस्तत्र मुनीनामाश्रमान् बहून् ददर्श राजलक्ष्मीर्निर्मितैः शुभशं शिभिः सभ्यत्परतरं चक्षु प्रस्फुरच्च तथाकरः स्फुरितस्तस्य राज्ञश्च संशितं शुभलक्षणं तस्य तीरे मुनिं दृष्ट्वा कुर्वाणैकमं जपम् अवतीर्य हयात्तस्मान् मुनीनामग्रतः स्थितः पृथक् पृथक् भवन्ति स मुनिस्तान् संस्थितव्रतान् कीर्ताञ्जलिपुटो भूत्वा दण्डवश्च वत्सप्रणम्य स हर्षेण महताभीष्टो बहुवा निर्प्रसादतमः तमुचुस्तेऽपि मुनये प्रसन्ना स्मो वयं तव कथयेष्वद्धवै राजन् यत्ते मनसि वर्तते। राजोवाच किं यूयं मग्रतापस किमख्यं भवतामपि किमर्थं नागता यूयं वदन्तु मम तत्त्वतः। मुनयोचु विश्वदेव वयं राजन् स्नानार्थं इह चागता मागो निकटमायात एतस्मात् पञ्चमे हनि अद्य एकादशी राजन् पुत्रदा नाम नामतः पुत्रं ददाति सो शुक्ला पुत्रदा पुत्रमीच्छताम्। राजोवाच एषं वै संशयो मह्यं श्रुतस्योत्पादने महान् यदि तुष्टा भवन्तो मे पुत्रो वै दीयतां ततः। मुनयोचु अस्मिन्नेव दिने राजन् पुत्रदा नाम वर्तते एकादशी विख्याता तिर्यतां वर्तमुत्तमम् आशीर्वादेन चास्माकं केशवस्य प्रसादतः अवश्यं तव राजेन्द्र पुत्र प्राप्तिर्भविष्यति इत्येव वचनात् तेषां कृतं राज्ञव्रतं शुभं द्वादश्यं पारणं कृत्वा मुनिं नत्वा पुनः पुनः आजगाम गृहे राज्ञी गर्भसमाददौ मुनीनां वचनेनैव पुत्रदाय प्रभावतः पुत्रो जातस्तथा काले तेजस्वी पुण्यकर्मकृत् पितरं तोषयामास प्रजापालो बभूवश एतस्मात् कारणात् राजन् कर्तव्यं पुत्रदाव्रतं लोकानां च हितार्थाय तवाग्रे कथितं मया एतद्व्रतं तु ये मर्त्य कुर्वन्ति पुत्रधाविदं तेषां चैव भवेत् पुत्रो ह्यवश्यं मोक्षभागिनम् पठन सर्वनाथ राजन् अश्वमेधफलं लभेत् इहलोके सुखं प्राप्य परलोके महीयते इति श्री जय जय श्री भविष्य उत्तर पुराणे श्रीकृष्णार्जुन संवादे पौष शुक्ल एकादशं पुत्रदा नाम्ने महात्म्यं सम्पूर्णम्। ओम श्री कृष्णार्पणमस्तु। हरे नमः।